त्री कात्यायनी अष्टोत्तरशतनामवली ॐ कल्याण्यै नमः ॐ त्रिपुरायै नमः ॐ बालायै नमः ॐ मायायै नमः ॐ त्रिपुरसुन्दर्यै नमः ॐ सुन्दर्यै नमः ॐ सौभाग्यवत्यै नमः ॐ क्लीङ्कार्यै नमः ॐ सर्वमङ्गलायै नमः ॐ ह्रीङ्कार्यै नमः ॐ स्कन्दजनन्यै नमः ॐ पराय नमः ॐ पञ्चदशाक्षि नमः ॐ त्रिलोक्यमोहनाधीसाय नमः सर्वासापुरवल्लभाय नमः ॐ सर्वसंशोभणादीसायै नमः ॐ सर्वसौभाग्यवल्लभाय नमः ॐ सर्वार्धसाधकादिय नमः ॐ सर्वारक्षकारादिपाय नमः ॐ सर्वरोगहरादीशाय नमः ॐ सर्वसिद्धिप्रदादिपायै नमः ॐ सर्वानन्दमयाधीशाय नमः ॐ योगिनीचक्रनायिकायै नमः ॐ भक्तानुरक्तायै नमः ॐ रक्ताङ्गै नमः ॐ शङ्करार्धशरीरन्यै नमः पुष्पबाणीक्षुकोदण्ड नमः वो पासाङ्कुशकराय नमः ॐ उज्ज्वलाय नमः ॐ सच्चिदानन्दलह्यै नमः ॐ श्रीविद्याय नमः ॐ परमेश्वर्यै नमः ॐ अनङ्गकुसुमोध्यानाय नमः ॐ चक्रेस्यै नमः ॐ भुवनेश्वर्यै नमः ॐ गुप्ताय नमः ॐ गुप्तराय नमः ॐ नित्याय नमः ॐ नित्यक्लिन्नाय नमः ॐ मदद्रवायै नमः ॐ महिन्यै नमः परमानन्ददायै नमः ॐ कामेश्यै नमः वों तरुणीकलायै नमः ॐ कलावत्यै नमः ॐ भगवत्यै नमः ॐ पद्मरागकिरीटिकायै नमः वों, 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 वों रक्तवस्त्रायै नमः ॐ रक्तभूषायै नमः ॐ रक्तगन्धानुलेपनाय नमः ॐ सौगिन्दिककलसद्विन्यै नमः ॐ मन्त्रिण्यै नमः ॐ तन्त्ररूपिण्यै नमः ॐ तत्त्वमध्यै नमः ॐ सिद्धान्तपुरवासिन्यै नमः ॐ श्रीमत्यै नमः ॐ चिन्मयै नमः ॐ देव्यै नमः ॐ कौलिन्यै नमः ॐ परदेवतायै नमः ॐ कैवल्यरेखायै नमः ॐ वसिन्यै नमः सर्वेश्वर्यै नमः ॐ सर्वमातृकायै नमः ॐ विष्णुस्वस्थै नमः ॐ वेदमध्यै नमः ॐ सर्वसन्प्रधायिन्यै नमः ॐ किङ्करीभूतगीर्वाण्यै नमः सुधा वापिविनोदिन्यै नमः ॐ मणिपुरसमासिनाय नमः ॐ अनाहताब्दनिवासिन्यै नमः ॐ विशुद्धचक्रनिलयायै नमः ॐ अज्ञापद्मनिवासिन्यै नमः ॐ अष्टत्रिंशत्कलामूल्यै नमः ं सुषुम्नाद्वारमध्यगाय नमः ॐ योगीश्वरमनोध्येयाय नमः ॐ परब्रह्मस्वरूपिण्यै नमः ॐ चतुर्भुजायै नमः ॐ चन्द्रचूडायै नमः ॐ पुरानागमरूपिण्यै नमः ओङ्कार्यै नमः ॐ विमलायै नमः ॐ विद्यायै नमः ॐ पञ्चब्रह्मरूपिण्यै नमः ॐ भूतेश्वर्यै नमः ॐ भूतमध्यै नमः ॐ पञ्चाशत्पीठरूपिण्यै नमः महारूपायै नमः ॐ कामाक्षी नमः ॐ दशमातृकायै नमः ॐ आधारशत्यायै नमः ॐ अरुणायै नमः ॐ लक्ष्मी नमः ॐ त्रिपुरभैरव्यै नमः ॐ पूजा पूजासमालोलाय नमः ॐ त्रिकोणमध्यनिलयाय नमः ॐ बिन्दुमण्डलनिलयालय नमः ॐ वसुकोणपुरावासाय नमः ॐ दशाद्वयावासिन्यै नमः ॐ चतुर्दशारचक्रास्ताय नमः ॐ वसुपद्मनिवासिन्यै नमः ॐ स्वराब्जपत्रनिवासिन्यै नमः ॐ वृत्तत्रयनिवासिन्यै नमः ॐ चतुरस्रस्वरूपास्याय नमः ॐ नवचक्रस्वरूपण्यै नमः ॐ महानित्यायै नमः विजयायै नमः ॐ कात्यायन्यै नमः इति श्रीकात्यायनी अष्टोत्तरशतनामवली सम्पूर्णम्